भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्याः द्वितीयभागस्य 37 पाठः। 37 अकारान्तः पुल्लिङ्गः, 37 शब्दः, प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः, पाठशब्दः, प्रथमा विभक्तिः एकवचनं। 37 विशेषणं, पाठः विशेष्यः। 37 सप्तत्रिंशत्, सप्तत्रिंशतां पूर्णः 37। 37वां पाठ। श्रीः, श्रीः ईकारान्तः स्त्रीलिङ्गः, श्री शब्दः, प्रथमा विभक्तिः एकवचनं। श्री। स्वस्ति, स्वस्ति अव्ययः क्षेम। काशीवासपूताचारान् सकलविद्यावदातमानसान् दाक्षिण्यौदार्यादिगुणालङ्कृतान् श्रीमतो हेरम्बशास्त्रिणः पञ्चवट्याः सन्तकुलोत्पन्नो दिवाकरः प्रणामपुरस्सरं विज्ञापयति। काशीवासपूताचारान्, अकारान्तः पुल्लिङ्गः, काशीवासपूताचारशब्दः, द्वितीया विभक्तिः बहुवचनं। सकलविद्यावदातमानसान्, अकारान्तः पुल्लिङ्गः, सकलविद्यावदातमानसशब्दः, द्वितीया विभक्तिः बहुवचनं। दाक्षिण्यौदार्यादिगुणालङ्कृतान्, अकारान्तः पुल्लिङ्गः, दाक्षिण्यौदार्यादिगुणालङ्कृतशब्दः, द्वितीया विभक्तिः बहुवचनं। श्रीमतः, तकारान्तः पुल्लिङ्गः, श्रीमत् शब्दः, द्वितीया विभक्तिः बहुवचनं। हेरम्बशास्त्रिणः, नकारान्तः पुल्लिङ्गः, हेरम्बशास्त्रिन् शब्दः, द्वितीया विभक्तिः बहुवचनं। पञ्चवट्याः, ईकारान्तः स्त्रीलिङ्गः, पञ्चवटी शब्दः, षष्ठी विभक्तिः एकवचनं। सन्तकुलोत्पन्नः, अकारान्तः पुल्लिङ्गः, सन्तकुलोत्पन्नशब्दः, प्रथमा विभक्तिः एकवचनं। दिवाकरः, अकारान्तः पुल्लिङ्गः, दिवाकरशब्दः, प्रथमा विभक्तिः एकवचनं। प्रणामपुरस्सरम्, अकारान्तः पुल्लिङ्गः, प्रणामपुरस्सरशब्दः, द्वितीया विभक्तिः एकवचनं। विज्ञापयति, विपूर्वक ज्ञापि धातुः, लट्लकार प्रथमपुरुषः एकवचनं। काशीवासपूताचारान् सकलविद्यावदातमानसान् दाक्षिण्यौदार्यादिगुणालङ्कृतान् श्रीमतः, विशेषणानि हेरम्बशास्त्रिणः विशेष्यः। सन्तकुलोत्पन्नः विशेषणं, दिवाकरः विशेष्यः। काश्यां वासः, काशीवासः। काशीवासेन पूतः आचारः यस्य सः काशीवासपूताचारः तान् काशीवासपूताचारान्। सकलाभिः विद्याभिः अवदातं मानसं यस्य सः सकलविद्यावदातमानसः तान् सकलविद्यावदातमानसान्। दक्षिणस्य भावः दाक्षिण्यम्, उदारस्य भावः औदार्यं। दाक्षिण्यं च औदार्यं च, दाक्षिण्यौदार्ये, दाक्षिण्यौदार्ये आदि येषां ते दाक्षिण्यौदार्यादयः। दाक्षिण्यौदार्यादिभिः गुणैः अलङ्कृतः, दाक्षिण्यौदार्यादिगुणालङ्कृतः, तान् दाक्षिण्यौदार्यादिगुणालङ्कृतान्। हेरम्बश्चासौ शास्त्री च, हेरम्बशास्त्री तान् हेरम्बशास्त्रिणः। पञ्चानां वटीनां समाहारः पञ्चवटी, तस्याः पञ्चवट्याः। सतां कुलं सन्तकुलं, सन्तकुले उत्पन्नः सन्तकुलोत्पन्नः। दिवाकरोति इति दिवाकरः। प्रणामः पुरस्सरति इति प्रणामपुरस्सरः, तं प्रणामपुरस्सरम्। काशी में रहने से पवित्र आचरण वाले, सकल विद्याओं से पवित्र मन वाले, सरलता उदारता आदि गुणों से सुशोभित श्रीमान हेरम्ब शास्त्री को पंचवटी के संत कुल में उत्पन्न दिवाकर प्रणाम करके विज्ञापित करता है,
सूचित करता है। यदत्राधुना सिंहस्थपर्व वर्तते, यत् अव्ययः, अत्र अव्ययः, अधुना अव्ययः, सिंहस्थपर्व, नकारान्तः पुल्लिङ्गः, सिंहस्थपर्वन् शब्दः, प्रथमा विभक्तिः एकवचनं, वर्तते वृतुवर्तने धातुः, लट्लकार प्रथमपुरुषः एकवचनं। सिंहे तिष्ठतीति सिंहस्थः, सिंहस्थश्चादः पर्व च, सिंहस्थ पर्व। कि अब यहाँ सिंहस्थ पर्व है। बहवो भारतीयाः प्रतिदिनं पञ्चवटीम् आयान्ति, कतिचित् दिनानि अस्मिन् स्थले निवसन्ति, यात्राकृत्यं च साधयन्ति। बहवः उकारान्तः पुल्लिङ्गः, बहुशब्दः, प्रथमा विभक्तिः बहुवचनं, भारतीयाः अकारान्तः पुल्लिङ्गः, भारतीयशब्दः, प्रथमा विभक्तिः बहुवचनं, प्रतिदिनम् अव्ययः, पञ्चवटीम् ईकारान्तः स्त्रीलिङ्गः, पञ्चवटी शब्दः, द्वितीया विभक्तिः एकवचनम्, आयान्ति आङ्पूर्वक या प्रापणे धातुः, लट्लकार प्रथमपुरुषः बहुवचनं, कतिचित् अव्ययः, दिनानि अकारान्तः नपुंसकलिङ्ग दिनशब्दः, द्वितीया विभक्तिः बहुवचनं, अस्मिन् सर्वनाम नपुंसकलिङ्ग इदं शब्दः, सप्तमी विभक्तिः एकवचनं, स्थले अकारान्तः नपुंसकलिङ्ग स्थलशब्दः, सप्तमी विभक्तिः एकवचनं, निवसन्ति निपूर्वक वसनिवासी धातुः, लट्लकार प्रथमपुरुषः बहुवचनं, यात्राकृत्यम् अकारान्तः नपुंसकलिङ्ग यात्राकृत्य शब्दः, द्वितीया विभक्तिः एकवचनं, च अव्ययः, साधयन्ति साधसंसिद्धौ धातुः, लट्लकार प्रथमपुरुषः बहुवचनं। बहवः विशेषणं, भारतीयाः विशेष्यः, कतिचित् विशेषणं, दिनानि विशेष्यः, अस्मिन् विशेषणं, स्थले विशेष्यः। बहुत सारे भारतीय प्रतिदिन पंचवटी को आते हैं, कुछ दिन इस स्थल में निवास करते हैं और यात्रा कृत्य को पूर्ण करते हैं। भगवतो रामचंद्रस्य निवासेन पावितेषा भूमिः, भगवतः तकारान्तः पुल्लिङ्गः, भगवत् शब्दः, षष्ठी विभक्तिः एकवचनं, रामचंद्रस्य अकारान्तः पुल्लिङ्गः, रामचंद्र शब्दः, षष्ठी विभक्तिः एकवचनं, निवासेन अकारान्तः पुल्लिङ्गः, निवास शब्दः, तृतीया विभक्तिः एकवचनं, पाविता आकारान्तः स्त्रीलिङ्गः, पाविता शब्दः, प्रथमा विभक्तिः एकवचनं, एषा सर्वनाम स्त्रीलिङ्ग एतत् शब्दः, प्रथमा विभक्तिः एकवचनं, भूमिः इकारान्तः स्त्रीलिङ्गः, भूमि शब्दः, प्रथमा विभक्तिः एकवचनं, भगवतः विशेषणं, रामचंद्रस्य विशेष्यः, पाविता एषा विशेषणे, भूमिः विशेष्यः। भगवान रामचंद्र के निवास से यह भूमि पवित्र हुई है। तपोवने सीता लक्ष्मणाभ्याम समेतः स दाशरथिर्यान्यलौकिकानि चेष्टितानि कृतवान्, तेषां साक्षीभूतानि विविधानि स्थलानि दृश्यन्तेऽत्र। तपोवने अकारान्तः नपुंसकलिङ्ग तपोवन शब्दः, सप्तमी विभक्तिः एकवचनं, सीता लक्ष्मणाभ्याम् अकारान्तः पुल्लिङ्गः, सीता लक्ष्मण शब्दः, तृतीया विभक्तिः द्विवचनं, समेतः अकारान्तः पुल्लिङ्गः, समेत शब्दः, प्रथमा विभक्तिः एकवचनं, सः सर्वनाम पुल्लिङ्ग तत् शब्दः, प्रथमा विभक्तिः एकवचनं, दाशरथिः इकारान्तः पुल्लिङ्गः, दाशरथि शब्दः, प्रथमा विभक्तिः एकवचनं, यानि सर्वनाम नपुंसकलिङ्ग यत् शब्दः, द्वितीया विभक्तिः बहुवचनं, अलौकिकानि अकारान्तः नपुंसकलिङ्ग अलौकिक शब्दः, द्वितीया विभक्तिः बहुवचनं, चेष्टितानि अकारान्तः नपुंसकलिङ्ग चेष्टित शब्दः, द्वितीया विभक्तिः बहुवचनं, कृतवान् तकारान्तः पुल्लिङ्गः, कृतवत् शब्दः, प्रथमा विभक्तिः एकवचनं, तेषां सर्वनाम नपुंसकलिङ्ग तत् शब्दः, षष्ठी विभक्तिः बहुवचनं, साक्षीभूतानि अकारान्तः नपुंसकलिङ्ग साक्षीभूत शब्दः, प्रथमा विभक्तिः बहुवचनं, विविधानि अकारान्तः नपुंसकलिङ्ग विविध शब्दः, प्रथमा विभक्तिः बहुवचनं,
स्थलानि अकारान्तः नपुंसकलिङ्गस्थलशब्दः प्रथमा विभक्तिः बहुवचनं दृश्यन्ते दृशिर्प्रेक्षणे धातुः लट् लकार प्रथमपुरुषः बहुवचनम् अत्र अव्ययः। सः विशेषणं दाशरथिः विशेष्यः। यानि अलौकिकानि विशेषणे चेष्टितानि विशेष्यः। साक्षीभूतानि विविधानि विशेषणे स्थलानि विशेष्यः। तपसः वनं तपोवनं तस्मिन् तपोवने सीता च लक्ष्मणश्च सीता लक्ष्मणौ ताभ्यां सीता लक्ष्मणाभ्याम्। दशरथस्यापत्यं दाशरथिः। लोके भवं लौकिकं न लौकिकम् अलौकिकं तानि अलौकिकानि। असाक्षी साक्षी संपद्यते तदभवत् साक्षीभूतं तानि साक्षीभूतानि। तपोवन में वह राम सीता और लक्ष्मण के साथ जिन अलौकिक चेष्टाओं को किया उनके साक्षीभूत नाना प्रकार के स्थल यहाँ दिखते हैं। भगवत्या गोदावर्या शुचीकृतोऽयं भूप्रदेशः। भगवत्या ईकारान्तः स्त्रीलिङ्गः भगवती शब्दः तृतीया विभक्तिः एकवचनं गोदावर्या ईकारान्तः स्त्रीलिङ्गः गोदावरी शब्दः तृतीया विभक्तिः एकवचनं शुचीकृतः अकारान्तः पुल्लिङ्गः शुचीकृतशब्दः प्रथमा विभक्तिः एकवचनम् अयं सर्वनाम पुल्लिङ्ग इदं शब्दः प्रथमा विभक्तिः एकवचनं भूप्रदेशः अकारान्तः पुल्लिङ्गः भूप्रदेशशब्दः प्रथमा विभक्तिः एकवचनम्। शुचीकृतः अयं विशेषणे भूप्रदेशः विशेष्यः। अशुचिः शुचिः संपद्यते तम अकरोत् शुचीकृतः। भुवः प्रदेशः भूप्रदेशः। भगवती गोदावरी के द्वारा यह भूप्रदेश शुद्ध किया हुआ है। पुरा किल श्रीशंकरं तपसा भृशमतोषयत् तपोनिधिर्गौतमः। पुरा अव्ययः किल अव्ययः श्रीशंकरम् अकारान्तः पुल्लिङ्गः श्रीशंकर शब्दः द्वितीया विभक्तिः एकवचनं तपसा सकारान्तः नपुंसकलिङ्ग तपस् शब्दः तृतीया विभक्तिः एकवचनं भृशम् अकारान्तः नपुंसकलिङ्ग भृश शब्दः द्वितीया विभक्तिः एकवचनम् अतोषयत् तुष तुष्टौ धातुः लङ्लकार प्रथमपुरुषः एकवचनं तपोनिधिः इकारान्तः पुल्लिङ्गः तपोनिधि शब्दः प्रथमा विभक्तिः एकवचनं गौतमः अकारान्तः पुल्लिङ्गः गौतम शब्दः प्रथमा विभक्तिः एकवचनं तपोनिधिः विशेषणं गौतमः विशेष्यः। तपोनिधिरिव यस्य सः तपोनिधिः। प्राचीन काल में तपोनिधि गौतम श्री शंकर को तप के द्वारा बहुत प्रसन्न किया। तदा वरम वृणु इति त्रिनेत्रेणादिष्टः स मुनिरयाचत। तदा अव्ययः वरम अकारान्तः पुल्लिङ्गः वरशब्दः द्वितीया विभक्तिः एकवचनं वृणु व्रीयवर्णे धातुः लोट्लकार मध्यमपुरुषः एकवचनम् इति अव्ययः त्रिनेत्रेण अकारान्तः पुल्लिङ्गः त्रिनेत्रशब्दः तृतीया विभक्तिः एकवचनम् आदिष्टः अकारान्तः पुल्लिङ्गः आदिष्टशब्दः प्रथमा विभक्तिः एकवचनं सः सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं मुनिः इकारान्तः पुल्लिङ्गः मुनिशब्दः प्रथमा विभक्तिः एकवचनम् अयाचत। टुयाच्री याच्यायां धातुः लङ्लकार प्रथमपुरुषः एकवचनं। त्रीणि नेत्राणि यस्य सः त्रिनेत्रः तेन त्रिनेत्रेण सः विशेषणं मुनिः विशेष्यः। तब वर चुनो ऐसा त्रिनेत्र के द्वारा आदिष्ट वह मुनि मांगा। हे कैलासपते अस्मान् दक्षिणापथवासिनो जनान् पावयितुं प्रहिणु स्वरध्वनिं भागीरथीम्। हे अव्ययः कैलासपते इकारान्तः पुल्लिङ्गः कैलासपति शब्दः संबोधन प्रथमा विभक्तिः एकवचनम् अस्मान् सर्वनाम अस्मत् शब्दः द्वितीया विभक्तिः बहुवचनं दक्षिणापथवासिनः नकारान्तः पुल्लिङ्गः दक्षिणापथवासिन् शब्दः द्वितीया विभक्तिः बहुवचनं जनान् अकारान्तः पुल्लिङ्गः जनशब्दः
द्वितीया विभक्तिः बहुवचनं पावयितुम् अव्ययः प्रहिणु प्रपूर्वक हि गतौ धातुः लोट्लकार मध्यमपुरुषः एकवचनं स्वर्धुनीम् ईकारान्तः स्त्रीलिङ्गः स्वर्धुनी शब्दः द्वितीया विभक्तिः एकवचनं भागीरथीम् ईकारान्तः स्त्रीलिङ्गः भागीरथी शब्दः द्वितीया विभक्तिः एकवचनं दक्षिणापथवासिनः विशेषणं जनान् विशेष्यः स्वर्धुनीं विशेषणं भागीरथीं विशेष्यः कैलासस्य पतिः कैलासपतिः दक्षिणापथे वसितुं शीलं यस्य सः दक्षिणापथवासी तान् दक्षिणापथवासिनः। हे कैलासपते, हम दक्षिणापथवासी लोगों को पवित्र करने के लिए स्वर्ग की नदी भागीरथी को भेजो। तेन ही सफलं भविष्यत्यस्माकं जीवितम् इति। तेन सर्वनाम नपुंसकलिंग तत्शब्दः तृतीया विभक्तिः एकवचनं हि अव्ययः सफलम् अकारान्तः नपुंसकलिंग सफल शब्दः प्रथमा विभक्तिः एकवचनं भविष्यति भूसत्तायां धातुः लृट् लकार प्रथमपुरुषः एकवचनं अस्माकं सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः बहुवचनं जीवितम् अकारान्तः नपुंसकलिंग जीवित शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। उससे हमारा जीवन सफल होगा ऐसा। अनया प्रार्थनया प्रीतः प्रभु पार्वतीशः क्षेत्रवरे त्र्यंबके गिरिशखरे व्यसृजत् गंगाम्। अनया सर्वनाम स्त्रीलिंग इदं शब्दः तृतीया विभक्तिः एकवचनं प्रार्थनया आकारान्तः स्त्रीलिंगः प्रार्थना शब्दः तृतीया विभक्तिः एकवचनं प्रीतः अकारान्तः पुल्लिङ्गः प्रीतशब्दः प्रथमा विभक्तिः एकवचनं प्रभुः उकारान्तः पुल्लिङ्गः प्रभुशब्दः प्रथमा विभक्तिः एकवचनं पार्वतीशः अकारान्तः पुल्लिङ्गः पार्वतीशशब्दः प्रथमा विभक्तिः एकवचनं क्षेत्रवरे अकारान्तः पुल्लिङ्गः क्षेत्रवरशब्दः सप्तमी विभक्तिः एकवचनं त्र्यंबके अकारान्तः पुल्लिङ्गः त्र्यंबकशब्दः सप्तमी विभक्तिः एकवचनं गिरिशिखरे अकारान्तः पुल्लिङ्गः गिरिशिखरशब्दः सप्तमी विभक्तिः एकवचनं व्यसृजत् विपूर्वक सृज विसर्गे धातुः लङ्लकार प्रथमपुरुषः एकवचनं गंगाम् आकारान्तः स्त्रीलिङ्गः गंगाशब्दः द्वितीया विभक्तिः एकवचनम् अनया विशेषणं प्रार्थनया विशेष्यः प्रीतः पार्वतीशः विशेषणे प्रभुः विशेष्यः क्षेत्रवरे विशेषणं त्र्यंबके विशेष्यः पार्वत्याः ईशः पार्वतीशः क्षेत्रेषु वरः क्षेत्रवरः तस्मिन् क्षेत्रवरे गिरेः शिखरः गिरिशिखरः तस्मिन् गिरिशिखरे। इस प्रार्थना से प्रसन्न पार्वतीश परमेश्वर क्षेत्रों में श्रेष्ठ त्र्यंबक में गिरिशिखर पर गंगा को छोड़ा। तस्मात् स्थानात् पूर्ववाहिनी निम्नगेयं गोदावरी प्रसरवती महता वेगेन नासिकं प्रति। तस्मात् सर्वनाम नपुंसकलिंग तत्शब्दः पंचमी विभक्तिः एकवचनं स्थानात् अकारान्तः नपुंसकलिंग स्थानशब्दः पंचमी विभक्तिः एकवचनं पूर्ववाहिनी ईकारान्तः स्त्रीलिंगः पूर्ववाहिनी शब्दः प्रथमा विभक्तिः एकवचनं निम्नगा आकारान्तः स्त्रीलिंगः निम्नगा शब्दः प्रथमा विभक्तिः एकवचनं इयं सर्वनाम स्त्रीलिंग इदं शब्दः प्रथमा विभक्तिः एकवचनं गोदावरी ईकारान्तः स्त्रीलिंगः गोदावरी शब्दः प्रथमा विभक्तिः एकवचनं प्रस्रवति प्रपूर्वक श्रुश्रवणे धातुः लट्लकार प्रथमपुरुषः एकवचनं महता तकारान्तः पुल्लिङ्गः महत् शब्दः तृतीया विभक्तिः एकवचनं वेगेन अकारान्तः पुल्लिङ्गः वेगशब्दः तृतीया विभक्तिः एकवचनं नासिकम् अकारान्तः पुल्लिङ्गः नासिकशब्दः द्वितीया विभक्तिः एकवचनं प्रति अव्ययः। तस्मात् विशेषणं स्थानात् विशेष्यः पूर्ववाहिनी निम्नगा इयं विशेषणानि गोदावरी विशेष्यः महता विशेषणं वेगेन विशेष्यः। पूर्वं वोढुं शीलम् अस्य इति पूर्ववाहिनी निम्नं गच्छति इति निम्नगा उस स्थान से पूर्व दिशा की ओर नीचे बहने वाली गोदावरी नदी
बहुत वेग से नासिक की ओर बहती है। अत्र पुनर्दक्षिणां दिशं सा परिवर्तते। अत्र अव्ययः पुनः अव्ययः दक्षिणाम् आकारान्तः स्त्रीलिङ्गः दक्षिणा शब्दः द्वितीया विभक्तिः एकवचनं दिशं शकारान्तः स्त्रीलिङ्गः दिश् शब्दः द्वितीया विभक्तिः एकवचनं सा सर्वनाम स्त्रीलिङ्गः तत् शब्दः प्रथमा विभक्तिः एकवचनं परिवर्तते। परिपूर्वक ऋतुवर्तने धातुः लट्लकार प्रथमपुरुषः एकवचनं। दक्षिणां विशेषणं दिशं विशेष्यः। यहाँ फिर वह दक्षिण दिशा की ओर परिवर्तित होती है। तेन नितान्तं पावनोऽसौ जलौघः मालिन्यं प्रमार्ष्टि निकटवर्तिनां। तेन सर्वनाम नपुंसकलिंग तत्शब्दः तृतीया विभक्तिः एकवचनं नितान्तम् अकारान्तः नपुंसकलिंग नितान्त शब्दः प्रथमा विभक्तिः एकवचनं पावनः अकारान्तः पुल्लिंगः पावन शब्दः प्रथमा विभक्तिः एकवचनम् असौ सर्वनाम पुल्लिंग अदस् शब्दः प्रथमा विभक्तिः एकवचनं जलौघः अकारान्तः पुल्लिंगः जलौघ शब्दः प्रथमा विभक्तिः एकवचनं मालिन्यम् अकारान्तः नपुंसकलिंग मालिन्य शब्दः द्वितीया विभक्तिः एकवचनं प्रमार्ष्टि प्रपूर्वक मृजु शुद्धौ धातुः लट्लकार प्रथमपुरुषः एकवचनं निकटवर्तिनां नकारान्तः पुल्लिंगः निकटवर्तिन् शब्दः षष्ठी विभक्तिः बहुवचनं। पावनः असौ विशेषणे जलौघः विशेष्यः। मलिनस्य भावः मालिन्यम् निकटे वर्तितुं शीलम् अस्य इति निकटवर्तिन् तेषां निकटवर्तिनाम्। उससे नितांत पावन यह जल प्रवाह पास में स्थित लोगों के मलिनता को शुद्ध करता है। विशेषतोऽधुना सिंहस्थे गुरौ पुण्यतरमेतत् तीर्थम्। विशेषतः अव्ययः अधुना अव्ययः सिंहस्थे अकारान्तः पुल्लिंगः सिंहस्थ शब्दः सप्तमी विभक्तिः एकवचनं गुरौ उकारान्तः पुल्लिंगः गुरुशब्दः सप्तमी विभक्तिः एकवचनं पुण्यतरम् अकारान्तः नपुंसकलिंग पुण्यतर शब्दः प्रथमा विभक्तिः एकवचनम् एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनं तीर्थम् अकारान्तः नपुंसकलिंग तीर्थ शब्दः प्रथमा विभक्तिः एकवचनं। सिंहस्थे विशेषणं गुरौ विशेष्यः पुण्यतरम् एतत् विशेषणे तीर्थं विशेष्यः। विशेषकर अब गुरु ग्रह के सिंह राशि में रहने पर यह तीर्थ पुण्यतर होता है। तस्मादेतत् स्थलं प्रेक्षणीयं भवद्भिरस्मिन् संवत्सरे। तस्मात् सर्वनाम नपुंसकलिंग तत्शब्दः पंचमी विभक्तिः एकवचनम् एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनं स्थलम् अकारान्तः नपुंसकलिंग स्थल शब्दः प्रथमा विभक्तिः एकवचनं प्रेक्षणीयम् अकारान्तः नपुंसकलिंग प्रेक्षणीय शब्दः प्रथमा विभक्तिः एकवचनं भवद्भिः तकारान्तः पुल्लिंगः भवत् शब्दः तृतीया विभक्तिः बहुवचनम् अस्मिन् सर्वनाम पुल्लिंग इदं शब्दः सप्तमी विभक्तिः एकवचनं संवत्सरे अकारान्तः पुल्लिंगः संवत्सर शब्दः सप्तमी विभक्तिः एकवचनम्। एतत् विशेषणं स्थलं विशेष्यः प्रेक्षणीयं विशेषणम् अस्मिन् विशेषणं संवत्सरे विशेष्यः। उससे यह स्थल इस साल आपके द्वारा देखे जाने योग्य है। क्षेत्रस्थाः क्षेत्रस्थान सम्मानयन्तु दर्शनेन। क्षेत्रस्थाः अकारान्तः पुल्लिंगः क्षेत्रस्थ शब्दः प्रथमा विभक्तिः बहुवचनं क्षेत्रस्थान अकारान्तः पुल्लिंगः क्षेत्रस्थ शब्दः द्वितीया विभक्तिः बहुवचनं सम्मानयन्तु संपूर्वक मानपूजायां धातुः लोट्लकार मध्य प्रथमपुरुषः बहुवचनं दर्शनेन अकारान्तः नपुंसकलिंग दर्शन शब्दः तृतीया विभक्तिः एकवचनं। क्षेत्रस्थ लोगों का दर्शन से सम्मान करें। सतां सद्भिः संगः कथमपि हि पुण्येन भवतु इति ईषत् परिवर्तितं कविवचनं सच्चितां यात्विति विज्ञप्तिः। सतां तकारान्तः पुल्लिंगः सत् शब्दः षष्ठी विभक्तिः बहुवचनं सद्भिः तकारान्तः पुल्लिंगः सत् शब्दः तृतीया विभक्तिः बहुवचनं संगः अकारान्तः पुल्लिंगः संग शब्दः प्रथमा विभक्तिः एकवचनं कथम अव्ययः अपि अव्ययः हि अव्ययः पुण्येन अकारान्तः नपुंसकलिंग पुण्य शब्दः
तृतीया विभक्ति एकवचनं भवतु। भूसत्तायां धातुः लोट् लकार प्रथमपुरुषः एकवचनम् इति अव्ययः ईषत् अव्ययः परिवर्तितम्। अकारान्तः नपुंसकलिङ्ग परिवर्तितशब्दः प्रथमा विभक्तिः एकवचनं कविवचनम्। अकारान्तः नपुंसकलिङ्ग कविवचनशब्दः प्रथमा विभक्तिः एकवचनं सत्यताम्। आकारान्तः स्त्रीलिङ्गः सत्यता शब्दः द्वितीया विभक्तिः एकवचनं यातु। या प्रापणे धातुः लोट् लकार प्रथमपुरुषः एकवचनम् इति अव्ययः विज्ञप्तिः। इकारान्तः स्त्रीलिङ्गः विज्ञप्तिशब्दः प्रथमा विभक्तिः एकवचनम्। सज्जनों के साथ संगति कैसे भी पुण्य से होवे। ऐसे थोड़ा परिवर्तित किया हुआ कविवचन सत्यता को प्राप्त होवे, ऐसी प्रार्थना है। इति शम